नमस्कार, संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व के पाठों में हमने लकारों के बारे में ज्ञान प्राप्त किया था और उसका अभ्यास भी किया था। आगे के पाठों में हम एक नूतन विषय का प्रारंभ करते हैं। नमो नमः। संस्कृत भाषा शिक्षणे भवताम सर्वेषां हार्दं स्वागतम्। पूर्वतनेषु बहुषु पाठेषु वयं लकाराणां विषये ज्ञानं प्राप्तवन्तः। व्यवहारे येषां लकाराणां प्रयोगः अधिकः भवति तेषु लकारेषु परस्मैपदिनां आत्मनेपदिनां उभयपदिनां चापि धातूनां रूपाणि कथं भवन्ति इति वयं ज्ञातवन्तः। तेषां प्रयोगप्रकारमपि ज्ञातवन्तः। इतः परं वयम् अन्यस्य एकस्य नूतनस्य विषयस्य आरम्भं कुर्मः। अहं कानिचित् वाक्यानि लिखामि। त्रीणि वाक्यानि लिखितवान्। भवन्तः एतानि वाक्यानि पठन्तु। बालः ग्रन्थं पठति। लता फलं खादति। वाहनं नगरं गच्छति। इदानीं अन्यानि अपि त्रीणि वाक्यानि लिखामि, पश्यन्तु। इदानीं भवतां मध्ये यः कोऽपि एकः वाक्यद्वयं पठतु। कः पठति? भवान् पठतु। बालः ग्रन्थं पठति। बालेन ग्रन्थः पठ्यते। समीचीनं। भवती अग्रिमवाक्यद्वयं पठतु। लता फलं खादति। लतया फलं खाद्यते। समीचीनं। भवती पठतु। वाहनं नगरं गच्छति। वाहनेन नगरं गम्यते। बालः ग्रन्थं पठति। बालेन ग्रन्थः पठ्यते। अनयोः वाक्ययोः अर्थः समानः, स्वरूपं किञ्चित् भिन्नमस्ति, प्रयोगः भिन्नः अस्ति। एवमेव लता फलं खादति, लतया फलं खाद्यते, अनयोः वाक्ययोः अपि अर्थः समानः। एवमेव वाहनं नगरं गच्छति, वाहनेन नगरं गम्यते, अनयोः वाक्ययोः अपि अर्थः समानः, किन्तु प्रयोगः भिन्नः अस्ति। एषः प्रयोगः कर्तरिप्रयोगः इति कथ्यते, एषः प्रयोगः कर्मणि प्रयोगः इति कथ्यते। एषः प्रयोगः कर्तृवाच्यः प्रयोगः,
एषः प्रयोगः कर्मवाच्यः प्रयोगः इत्यपि नामान्तरमपि अस्ति। बालः कार्यं करोति, बालेन कार्यं क्रियते। इन दोनों ही वाक्यों का अर्थ समान है, किंतु प्रयोग भिन्न है। पहला प्रयोग बालः कार्यं करोति कर्तृ प्रयोग या कर्तृवाच्य कहलाता है। बालेन कार्यं क्रियते यह प्रयोग कर्मणि प्रयोग या कर्मवाच्य कहलाता है। इदानीं अन्यानि अपि कानिचित् वाक्यानि लिखामि, पश्यन्तु। एतानि वाक्यानि पठन्तु। सीता हसति, अतुलः तिष्ठति, पुष्पं विकसति। एतेषां पुरतः अन्यानि त्रीणि वाक्यानि लिखामि, पश्यन्तु। एतानि अपि पठन्तु। सीतया हस्यते, अतुलेन स्थीयते, पुष्पेण विकस्यते। पूर्वं यथा उक्तं तथैव सीता हसति, सीतया हस्यते। अनयोः वाक्ययोः अर्थः समानः, किन्तु प्रयोगः भिन्नः अस्ति। एषः कर्तरि प्रयोगः, एषः भावे प्रयोगः इति उच्यते। एवमेव अतुलः तिष्ठति, अतुलेन स्थीयते। अनयोः अपि अर्थः समानः, प्रयोगः भिन्नः। पुष्पं विकसति, पुष्पेण विकस्यते। अर्थः समानः, प्रयोगः भिन्नः। एषः कर्तरि प्रयोगः, एषः भावे प्रयोगः। ज्ञातम्? समीचीनम्। एतदेव अन्येन प्रकारेण अपि विवरीतुं शक्यते। सकर्मकाः सन्ति, अकर्मकाः अपि सन्ति इति वयं पूर्वमेव ज्ञातवन्तः। सकर्मकधातूनां प्रयोगः द्विविधः भवति। कर्तरिप्रयोगः, कर्मणिप्रयोगः इति। एवमेव अकर्मकधातूनामपि प्रयोगः द्विविधः भवति। कर्तरिप्रयोगः, भावे प्रयोगः इति। ज्ञातं वा? ज्ञातम्। तर्हि वदन्तु, सकर्मकधातूनां द्विविधः प्रयोगः कः? कर्तरि प्रयोगः, कर्मणि प्रयोगः। अकर्मकधातूनां द्विविधः प्रयोगः कः? कर्तरि प्रयोगः, भावे प्रयोगः। बहु समीचीनम्। सीता हसति, सीतया हस्यते। इन दोनों ही वाक्यों का अर्थ समान है, किंतु प्रयोग भिन्न है।
पहले वाक्य का प्रयोग कर्तृवाच्य में किया गया है और दूसरे वाक्य का प्रयोग भाववाच्य में किया गया है। सरल रूप में हम ऐसे भी कह सकते हैं कि सकर्मक धातुओं का प्रयोग कर्तृवाच्य एवं कर्मवाच्य में किया जाता है एवं अकर्मक धातुओं का प्रयोग कर्तृवाच्य में एवं भाववाच्य में किया जाता है। अत्र पठ्यते, लिख्यते, गम्यते, विकस्यते इत्यादीनि रूपाणि वयं प्रयुक्तवन्तः। अत्र वस्तुतः धातुः मध्ये एकः यकारः भवति, अनन्तरं ते, एवमेव लिख, या, ते, गम धातुः, या, ते। तन्नामा मध्ये कश्चन यकारः भवति, ते अस्ति एव। रूपाणि एतेन क्रमेण भवन्ति। केषुचित् धातुषु मध्ये विद्यमानः अकारः गच्छति, रूपं तु पठ्यते, लिख्यते, गम्यते, विकस्यते, स्थीयते, उद्यते, एवं क्रमेण रूपाणि भवन्ति। कर्मणि प्रयोग और भाव प्रयोग में धातुओं के आगे या जोड़ दिया जाता है और बाद में आत्मने पद भी होता है, जैसे पठ या ते पठ्यते, लिख या ते लिख्यते, हस्यते आदि। इदानीं अहम् कानिचित् क्रियापदानि वदामि। अहम् कर्तरि रूपं वदामि, भवन्तः कर्मणि रूपं वदन्तु। गच्छति गम्यते, वदन्तु गच्छति गम्यते। पठति पठ्यते, लिखति लिख्यते, पतति पत्यते, क्रीडति क्रीड्यते, खादति खाद्यते, त्यजति त्यज्यते, रक्षति रक्ष्यते, सूचयति सूच्यते, ददाति दीयते, नयति नीयते, पिबति पीयते, पश्यति दृश्यते, शृणोति श्रूयते, करोति क्रियते, एवमेव क्रीणाति इत्यस्य क्रियते इति भवति, वदन्तु क्रीणाति क्रियते, आह्वयति इत्यस्य आहूयते इति रूपं भवति, आह्वयति आहूयते। एतेषां रूपाणां वाक्येषु कथं प्रयोगः करणीयः इति इदानीं जानीमः। अत्र सर्वदा एका जागरूकता वोढव्या। पठ्यते इत्यस्ति, अस्य कर्ता यः अस्ति, कर्तृवाचकः शब्दः सर्वदापि तृतीयान्तः एव भवेत्। पठ्यते, बालेन पठ्यते। केन पठ्यते? बालेन पठ्यते। बालेन पठ्यते, रामेण पठ्यते, सीतया पठ्यते, चंद्रशेखरेण पठ्यते, अमितया पठ्यते। सर्वदापि कर्तृवाचकः शब्दः तृतीयान्तः एव भवेत्। यथा लिख्यते, केन लिख्यते? गोविंदेन लिख्यते, नित्यानंदेन लिख्यते, सुधया लिख्यते,
तृतीया विभक्त्यन्तमेव भवेत्। इदानीं वयम् एकम् अभ्यासं कुर्मः। अहं कर्मणि प्रयोगे भावे प्रयोगे वा एकं क्रियापदं लिखामि, यथा दृश्यते। एतस्य कर्तृवाचकः शब्दः बोद्धिः वक्तव्यः। एकः एकं शब्दं वदतु, परन्तु स्मरन्तु कर्तृवाचकः शब्दः तृतीया विभक्त्यन्तः एव भवेत्। आरम्भं करोतु। रामेण दृश्यते। भटया दृश्यते। बालिकया दृश्यते। भगिन्या दृश्यते। पित्रा दृश्यते। अध्यापकेन दृश्यते। मित्रेण दृश्यते। महाराजेण दृश्यते। पद्मनाभेन दृश्यते। मया दृश्यते। त्वया दृश्यते। मात्रा दृश्यते। अन्यदेकं क्रियापदं लिखामि, हस्यते। पश्यामि इदानीं केन केन हस्यते इति। भवती आरम्भं करोतु। अग्रजया हस्यते। पितामह्या हस्यते। अमितया न हस्यते। न हस्यते। रमेशेन हस्यते। ललितया हस्यते। गोविन्देन हस्यते। रमया हस्यते। सदानन्देन हस्यते। एतया न हस्यते। गीतया हस्यते। वसुधया हस्यते। एवञ्च अस्माभिः स्पष्टतया ज्ञातं यत् कर्मणि प्रयोगे भावे प्रयोगे च सर्वदापि कर्तृवाचकः शब्दः तृतीया विभक्त्यन्तः एव भवति इति। ज्ञातम्? ज्ञातम्। समीचीनं। तर्हि प्रयोगविषये इतोपि विस्तरं वयम् अग्रिमेषु पाठेषु ज्ञास्यामः। अब आपने जान ही लिया होगा कि कर्तृवाच्य में कर्तृवाचक शब्द में तृतीया विभक्ति का प्रयोग होता है। अभी तक हमने जो भी वाक्य सुने हैं उनमें कर्तृवाचक शब्द में तृतीया विभक्ति का ही प्रयोग किया गया था। प्रयोगों के बारे में और भी जानकारी हम आगे के पाठों में प्राप्त करेंगे। पातितोपि कराघाते उत्पतत्येव कन्दुकः। पातितोपि कराघाते उत्पतत्येव कन्दुकः। प्रायेण साधुवृत्तानां प्रायेण साधुवृत्तानां अस्थायिन्यो विपत्तयः। अस्थायिन्यो विपत्तयः। पातितोपि कराघाते उत्पतत्येव कन्दुकः। प्रायेण साधुवृत्तानां अस्थायिन्यो विपत्तयः। अस्थायिन्यो विपत्तयः। अस्मिन् सुभाषिते सुभाषितकारः सच्चारित्र्यवतां पुरुषाणां परिस्थितिं वर्णयति। तादृशानां मनुष्याणां विपत्तयः सम्भवन्ति एव, तथापि
यावत्यः विपत्तयः भवन्ति चेदपि ते मनुष्याः हताशाः न भवन्ति, विपत्तिभिः दीर्घकालं पीडिताः अपि न भवन्ति, झटिति एव स्वीयां पूर्वतनीं स्थितिं प्राप्य यथा पूर्वं ते कार्यं कुर्वन्ति। अत्र एकम् उदाहरणं दर्शितमस्ति, क्रीडार्थं कन्दुकः स्वीक्रियते, कन्दुकं पुनः पुनः प्रहराम चेदपि अधः गतः अपि कन्दुकः पुनः उत्पतत्येव, एवमेव सत्पुरुषाः अपि भवन्ति। जिस प्रकार गिराई हुई गेंद हाथों के प्रहार से पुनः ऊपर की ओर उठती है, उसी प्रकार सज्जन लोगों की विपत्तियां भी अधिक काल तक नहीं ठहरती हैं, अर्थात चिर स्थाई नहीं होती हैं, किंचित क्षण के लिए ही होती हैं, पुनः वे अपनी ही उसी अवस्था में आ जाते हैं। द्वित्र सहस्र वर्षेभ्यः पूर्वतनी काचित् कथा। गुजरात राज्यस्य किंचन समुद्र तीरम्, कदाचित् केचन नाविकाः तत्र आगतवन्तः। दूरप्रयाणेन ते अत्यन्तं श्रान्ताः आसन्, तेषां वस्त्राणि मलिनानि आसन्, सर्वेपि ते बुभुक्षया पीड्यमानाः आसन्, दीनाः ते प्रायः षष्टिसंख्याकाः जनाः ग्रामे इतस्ततः सञ्चारम् आरब्धवन्तः। ग्रामीणाः सर्वे तान् दृष्ट्वा विस्मिताः जाताः, एते के स्युः इति वार्तालापमपि आरब्धवन्तः। अपरिचिताः केचन ग्रामे एवम् इतस्ततः अटन्तः सन्ति इति वार्ता महाराजस्य कर्णपथम् अपि आगता। तदा महाराजः तान् सर्वान् स्वसमीपम् आनेतुं सैनिकान् प्रेषितवान्। सैनिकाः गत्वा तान् महाराजसमीपम् आनीतवन्तः। महाराजः तेषां परिचयम् आगमनप्रयोजनं चापि पृष्टवान्। तदा तेषां प्रमुखः कश्चन महाराजं निवेदितवान्, महाराज वयम् ईरानदेशीयाः, तत्रत्यः महाराजः अस्माकं विषये दौर्जन्यम् आचरति, तस्य दुःशासनं सोढुम् अशक्ताः वयम्, अन्यत्र कुत्रापि वा गत्वा सुखेन शान्त्या जीवनं करिष्यामः इति चिन्तयित्वा अत्र आगतवन्तः, कृपया अस्मान् रक्षतु इति। अयं च महाराजः नितरां करुणाशीलः, सः झटिति सेवकान् उक्त्वा दुग्धम् आनायितवान्। तेषु सर्वेभ्यः अपि चषकमितं फेनपूर्णं दुग्धं दत्तवान्। नाविकनायकः नितरां सन्तुष्टः अभवत्, सः किञ्चित् शर्करा अपेक्षिता इति प्रार्थितवान्, शर्करा अपि आनीता। सः दुग्धे शर्करां योजयन् महाराजम् उक्तवान्, महाराज दुग्धे शर्करायाः योजनेन दुग्धस्य रुचिः अधिका भवति, भवान् कृपया अस्मभ्यम् आश्रयं ददातु, वयमपि भवतां प्रजाजनैः सह तिष्ठामः, अस्माकं सहवासेन भवतामपि सुखम् अधिकं करिष्यामः, वयमपि सुखेन जीविष्यामः इति। तस्य वचनं श्रुत्वा महाराजः अत्यन्तं सन्तुष्टः अभवत्, सः तेषाम् आश्रयं रक्षणञ्च दत्तवान्। ततः आरभ्य ते अत्र सुखेन निवासं कृतवन्तः, अस्माकं जीवनमपि समृद्धं कृतवन्तः। कथायाः अर्थः ज्ञातः वा? आम् ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं पर समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।